श्रीगुरुभ्यो नमः। हरिः ओम्। श्लोकाध्ययनम् इत्याख्यायां मालिकायाम् अद्यतन श्लोकः एवम् अत्र विद्यते। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। एतस्य श्लोकस्य पदच्छेदः एवं भवति। सरस्वती नमः तुभ्यं वरदे कामरूपिणि विद्यारम्भं विद्या आरम्भम् इति दीर्घसन्धिः करिष्यामि सिद्धिः भवतु मे सदा। एतस्य श्लोकस्य अन्वयं पश्यामः। वरदे कामरूपिणी हे सरस्वती तुभ्यं नमः विद्यारम्भं करिष्यामि सदा मे सिद्धिः भवतु। अत्र सरस्वत्याः प्रार्थना अस्ति। हे वरदे सरस्वती, वरं ददाति इति वरदा, तत्सम्बुद्धौ वरदे। कामरूपिणी इच्छारूपिणी अस्ति सरस्वती। कदाचित् पुस्तकरूपेण आगच्छति, कदाचित् दूरदर्शनरूपेण, सङ्गणकरूपेण, मातृरूपेण, पितृरूपेण, गुरुरूपेण, एवं भिन्नभिन्नरूपेण विद्या आयाति। अतः सरस्वत्याः कामरूपं वयं दृष्ट्वा तां कामरूपिणी इति पूजयामः। हे कामरूपिणी, कामरूपिणी इति प्रथमायां, कामरूपिणी इति सम्बुद्धौ। सरस्वती सरस्वती देवी तुभ्यं नमः, ते नमः। विद्यारम्भं करिष्यामि, शिक्षणस्य अध्ययनस्य आरम्भं करिष्यामि। इदानीं सदा मे सिद्धिः भवतु, नाम यत् ज्ञानम् अहं प्राप्नोमि तत् ज्ञानं मम जीवने सफलत्वम् आयातु, अथवा येन अहं विद्यायाः परिपूर्णतां प्राप्नोमि तथा त्वम् अनुग्रहं कुरु इति अत्र सामान्यभावार्थः विद्यते। अयं श्लोकः अनुष्टुप् छन्दसि अस्ति। पुनः गायामः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सरस्वती इति केचन दोषं कुर्वन्ति। सरस्वती, हे सरस्वती इकारान्तस्य सम्बोधनायां सरस्वती इति ह्रस्वाक्षरम् अन्ते भवति। एवमेव कामरूपिणी इति दीर्घाक्षरं नास्ति। कामरूपिणी इति सम्बोधना प्रथमायां रूपं तत् भवति। तथैव शुद्धोच्चारणं करवाम। अस्तु, अग्रिमं श्लोकं स्वीकृत्य पुनः आगच्छामि। धन्यवादः।